ऐश्वर्यभक्तिदो रक्षे यदुराजवरप्रदा अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्यविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेत् नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं
ईशो योगिनां हृदये स्थितः अनिल्यां वरदः शम्भुः कौबेर्यां जगतः प्रभुः ऐशान्यां पातु मे रामो उद्वातु महामुनिः षडक्षरो महामन्त्रपाद्वधस्ता जगत्पिता ऐश्वर्यभक्तिदो रक्षे यदुराजवरप्रदा अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेताళాक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेत् नरः जन्ममृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झोपडेव महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभियं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा
ऐश्वर्य पंक्तिदो रक्षे यदुराजवरप्रदा अकार दीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कमालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठे नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं क्षुत्पडेव महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभ्यं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा दत्तं
भयभक्तिदो रक्षे यदुराजवरप्रद अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेत् नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिम्
शकिनी भूता डकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेत् नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झोपडेव महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभियं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायणविरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् स्थावरं जङ्गमात्मानं दत्तात्रेय नमोऽस्तु ते ऐन्द्रियां पातु महावीर्यो वहन्यां प्रणवपूर्वकम् यां यां दत्तात्रेयो रक्षे निरुद्यां भक्तवत्सल प्रतीच्यां पातु योगिशो योगिनां हृदये स्थितः अनिल्यां वरद शम्भुः कौबेर्यां जगतप्रभु ऐशान्यां पातु मे रामो उद्वातु महामुनिः षडक्षरो महामन्त्र पाद्वधस्ता जगत्पिता
ऐश्वर्यभक्तिदो रक्षे यदुराजवरप्रदा अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्यविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पतेन्नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झोपडेव महात्मानं विश्ववन्द्यं प्रभुं गयुम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभियं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा
पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेताళాక్షోటిङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्या विचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेन्नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झोपडेव महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभियं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् स्थावरं जङ्गमात्मानं दत्तात्रेय नमोऽस्तु ते ऐन्द्रियां पातु महावीर्यो वहन्यां प्रणवपूर्वकं यां यां दत्तात्रेयो रक्षे निरुद्यां भक्तवत्सलः प्रतीच्यां पातु योगिशो योगिनां हृदये स्थितः अनिल्यां वरदः शम्भुः कौबेर्यां जगतः प्रभु ऐशान्यां पातु मे रामो
जगत्पिता ऐश्वर्यभक्तिदो रक्षे यदुराजवरप्रदा अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेद्भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूताडकिनी काकिनी तथा ब्रह्मराक्षसवेताళాక్షోటిङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेन्नरः जन्ममृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मया मुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झुम्पडेव महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं
संशयः यदिदं पठति नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूता डाकिनी काकिनी तथा ब्रह्मराक्षसवेताళాక్షోటిङ्कमालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पठेन्नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेशं कार्तवीर्यवरप्रदम् तत्त्वं सनातनं नित्यं निर्विकल्पं निरामयम् त्रिगुणं त्रिगुणातीतं त्रियामावतिमौलिकं रामं रमापतिं कृष्णं गोविन्दं पीतवासं दिगम्बरं नागहारं व्याघ्रचर्मोत्तरीयकं भस्मगन्धादिलिप्ताङ्गं मायामुक्तं जगत्पति निर्गुणं च गुणोपेतं विश्वव्यापिनमीश्वरं झूपडेवा महात्मानं विश्ववन्द्यं प्रभुं द्वयम् दत्तं सनातनं नित्यं निर्विकल्पं निरामयम् किरीटकुण्डलाभियं च युक्तं राजीवलोचनं चन्द्रानुजं चन्द्रवक्त्रं रुद्रमिन्द्रादिवन्दितं नारायण विरूपाक्ष दत्तात्रेय नमोऽस्तु ते अनन्तकमलाकान्त औदुम्बरस्थिता प्रभो निरञ्जना महायोगिन् दत्तात्रेय नमोऽस्तु ते महाबाहो मुनिमणे सर्वविद्याविशारदा
पस्तात् जगत्पिता ऐश्वर्यभक्तिदो रक्षे यदुराजवरप्रदा अकारदीक्षकारान्तः सदा रक्षेत् विभुः स्वयम् आदिनाथस्य दत्तस्य हृदयं सर्वकामदम् दत्तं दत्तं पुनर्दत्तं यो वदेत् भक्तिसंयुतः तस्य पापानि सर्वाणि क्षयं यान्ति न संशयः यदिदं पठते नित्यं हृदयं सर्वकामदं पिशाचशाकिनी भूता डाकिनी काकिनी तथा ब्रह्मराक्षसवेतालाक्षोटिङ्कबालभूतकः गच्छन्ति पठनादेव नात्र कार्याविचारणा अपवर्गप्रदं साक्षात् मनोरथप्रपूरकम् एकवारं द्विवारं च त्रिवारं च पते नरः जन्म मृत्युदधिं तीर्त्वा सुखं प्राप्नोति भातिमान् दत्तं सनातनं नित्यं निर्विकल्पं निरामयं हरिं शिवं महादेवं सर्वभूतोपकारकं नारायणं महाविष्णुं सर्गस्थित्यन्तकारणं निराकारं च सर्वेषं कार्तवीर्यवरप्रदम् सनातनं नित्यं
जगत्पिता ऐश्वर्यभक्तिदो रक्षे यदुराजवर